अथ चैनं नित्यजातम् अथ चैनं नित्यजातम् अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं नित्यं वा मन्यसे मृतं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो तथापि त्वं महाबाहो तथापि त्वं महाबाहो नैवं शोचितुमर्हसि नैवं शोचितुमर्हसि नैवं शोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतम् अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतम् अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि तथापि त्वं महाबाहो नैवं शोचितुमर्हसि तथापि त्वं महाबाहो नैवं शोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि